मृत्युस्सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्च नारीणाम् स्मृतिर्मेधा धृतिः क्षमा मृमेले मृत्युस्मृत्युमृमिले ब्रुत्युस्... ब्रुत्यु। ब्रु आगत मृत्युसर्व हरश्चाहम् मेले सः आघात हरश्चाहम् उद्भवश्च भविष्यताम् उद्भवश्च इति रीति दीर्घ दीर्घमाबारु उद्भवश्च शब्द ना अक्षर ह्रस्व इ उद्भवश्च भविष्यताम् ಕೀರ್ತಿಶ್ರೀರ್ವಾಕ್ಚ ನಾರೀಣ ಕೀರ್ತಿಶ್ ಕೀರ್ತಿ ಕೀ ದೀರ್ಘ ನಂತರ ಅರ್ಧರ ಮುಂದೆ ತಿ ವಿಸರ್ಗದ ಉಚ್ಚಾರಣೆ ಅರ್ಧಶ ಕೀರ್ತಿಶ್ರೀರ್ವಾಕ್ಚ ಶ್ರೀರ್ ಶ್ರೀ ದೀರ್ಘ ನಂತರ ಅರ್ಧರ ಶ್ರೀರ್ ವಾಕ್ಚ ನಂತರ ಅರ್ಧಕ ಪೂರ್ತಿ ಚ ಸಂಯುಕ್ತಕ್ಷರ ಬಂದಿದೆ श्रीर्वाक्च च नारीणां अक्षर दीर्घ नारीणां स्मृतिर्मेधा स्मृतिर् स्मृतिर् स्मृति नन्तर अर्धर स्मृतिर्मेधा ध महाप्राण दीर्घ स्मृतिर्मेधा महा धृतिः क्षमा धृतिः क्षमा विसर्गदे उच्चारणे ಇಲ್ಲಿ ಹ ರೀತಿ ಬರಬೇಕು ಮುಂದೆ ಕ್ಷ ಕ್ಷಮ ಬಂದ ಕಾರಣ ಸ್ಮೃತೇರ್ ಮೇಧಾಧೃತೆ ಕ್ಷಮ ನೋಡೋಣ ಪೂರ್ತಿ ಶ್ಲೋಕ ಮತ್ತೊಮ್ಮೆ ಮೃತ್ಯಃ ಸರ್ವಹರಶ್ಚಾಹ ಮುದ್ಭವಶ್ಚ ಭವಿಷ್ಯತಾಂ कीर्तिश्रीर्वाप् च नारीणां स्मृतिर्मेधा दृतिः क्षमा बृहत्सामतथासाम्नां गायत्री छन्दसामहं मासानां मार्गशी ऋतूनां कुसुमाकरः बृहत् साम बृहत् बृहनन्तर ब्रु... अर्दत बृहत्साम तथा था महाप्राण दीर्घ बृहत् साम तथा साम्ना सा अर्दम पूर्तिना अनुस्वारद उच्चारणे कवर्गद अनुनासिकद रीति साम्ना साम्ना बृहत् सामतथा साम्नां, साम्नां, साम्नां गायत्री यो मेले आघात त्रि दीर्घ गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं मासानां मूर् अक्षर दीर्घ मार्गशीर् मलो तालव्यश नन्तर मूर्दन्य श मार्गशीर्षोऽहं ऋतूनां ऋतूनां कुसुमाकरः नोडोण पूर्तिश्लोकमूलगीतय प्रकार बृहत् साम तथा साम्नाङ्गायत्री छन्दसामहं मा मार्गशीर्षो मृतूनां कुसुमाकरः तेजस्तेजस्विनामहं। तेजस्तेजस्विनमहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् द्यू लयतामस्मि श्लोक प्रारम्भ आगत संयुक्तक्षर द्युदीर्घ द्यूतञ्छलयतामस्मि तेजस्तेजस्वि तेजस्तेजस्विनामहं तेजस् तेज आनन्तर अर्धस तेजस् ते मुन्दे तेजस्वि जमेले आगत तेजस्वि ನಾಮಹಂ ಒಟ್ಟಿಗೆ ಹೇಳಿದಾಗ ತೇಜಸ್ ತೇಜಸ್ವಿ ನಾಮಹಂ ಜಯೋಸ್ಮಿ ವ್ಯವಸಾಯೋಸ್ಮಿ ಜಯೋಸ್ಮಿ ಯೋ ದೀರ್ಘ ಬಂದು ನಂತರ ಆಘಾತ ಸ್ಮಿ ಮೇಲೆ ಆಘಾತ ಮುಂದೆ ವ್ಯ ಸಂಯುಕ್ತಕ್ಷರ ಬಂದ ಕಾರಣ ಜಯೋಸ್ಮಿ ವ್ಯವ स्मिव्यवसायोऽस्मि जयोस्मिव्यवसायोऽस्मि सतत्वं सतत्ववतामहं सतत्वं सतत्वं सतत्ववतामहम् नोडोण पूर्तिश्लोक मूलगीतया प्रकार द्यूतञ्चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोस्मि सत्त्वं सत्त्ववतामहम्